वेदाविनाशिनं नित्यं य एनमजमव्ययम्। कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वेद अविनाशिनं नित्यं यः एनम् अजम् अव्ययम् कथं सः पुरुषः पार्थ कं घातयति हन्ति कम्। वेदाविनाशिनं नित्यं वेदाविनाशिनं नित्यं ययेनमजमव्ययम् ययेनमजमव्ययम्। कथं सः पुरुषः पार्थ कथं स पुरुषः पार्थ कं घातयति हन्तिकम् कं घातयति हन्तिकम्। वेदाविनाशिनं नित्यं ययेनमजमव्ययम् वेदाविनाशिनं नित्यं ययेनमजमव्ययम्। कथं सः पुरुषः पार्थ कं घातयति हन्तिकम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम्। वेदाविनाशिनं नित्यं ययेनमजमव्ययम् कथं सः पुरुषः पार्थ कं घातयति हन्तिकम्। वेदाविनाशिनं नित्यं ययेनमजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम्।